श्रियं देवी मुपावये श्रीरमां देवीर्दूषतां तां सोऽस्मितां हिरण्यप्राकारां नागं ज्वलन्तीं क्रेतां सर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिरोपावये श्रियं चन्द्रां प्रभासां यस्तां ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मनीवीं शरणं प्रपद्ये ओलक्ष्मीरमेधस्य तां काङ्ग्रिणे आदित्यवर्णे तपसोदितातो वनस्पतिस्तववृक्षो प्रविल्वा तस्य फलानि तपसामृतं यान्तरायाश्च बाह्या
प्रजायतो तस्मात् दत्वा प्रजायन्तो ये केतो प्रजाततो गावो प्रजाग्रे तस्मात् जाता अजावया संयज्ञन्वहसि लोक्षणपूर्वं जातमग्रता तेन देवाय जनितो शाद्याः विषयश्च
शरणं प्रपद्ये।